आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतं तस्यार्धस्य परस्य चार्धमपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिर्नीयते। जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनां? वयं जानीमः मनुष्याणाम् आयुः प्रायः शतवर्षाणि एव। एकः मनुष्यः तस्य आयोः अर्धम् अर्थात् पञ्चाशत् वर्षाणि निद्रायाम् एव व्ययीकरोति। अधुना तस्य समीपे केवलं पञ्चाशत् वर्षपरिमितं कालावधिः परिशिष्टः अस्ति। जीवितुं किमपि कार्यं कर्तुं वा संपादनं कर्तुं वा सः तस्य उपयोगं कर्तुं शक्नोति। एतस्य अर्धम् अर्थात् पञ्चविंशति वर्षाणि बाल्ये शैशवे वार्धक्ये मनुष्यः व्ययीकरोति। इदानीं केवलं पञ्चविंशति वर्षाणि परिशिष्टानि सन्ति। पुनः मनुष्यः शेषं पञ्चविंशति वर्षाणि अपि रोगे बन्धुजनानां मित्राणां वियोगे दुःखे सेवायां नीयते। मनुष्यस्य जीवनं जलतरङ्गः इव चञ्चलम् अशाश्वतम् अस्ति खलु? यदा वस्तुस्थितिः एतादृशी अस्ति तदा मनुष्यः कथं सुखम् अनुभूयेत्? एतत् सुभाषितस्य तात्पर्यम् अस्ति। मम विचारः एषः अस्ति यत् सुभाषितस्य एकः अपरः अर्थः अपि अस्ति। मनुष्यस्य जीवने अनेकाः सुखकराः विषादपूर्णाः घटनाः भवेयुः, परन्तु मनुष्यः यदि जीवितकाले परस्परसहयोगेन स्नेहेन जीवति तर्हि यत्किमपि आयुः तस्य अस्ति सः सुखेन जीवितुं शक्नोति। सत्यं खलु?